हरेः पुलकभूषणमाश्रयन्ति शृङ्गाण्डनेन मुकुटाभरणं कमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदातु मम मङ्गलदेवताया मुग्धा मुहुर्विदधनीवदने मुरारेः प्रेमद्रवाप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्सलेन सा मे श्रियं दिशतु सागरसम्भवाया आमीलिताक्षमभिदं यमुनामुकुन्दम् आनन्दकन्दमनिमेषमनन्दतन्त्रम् आकेकरस्थितकनीकपक्ष्मनेत्रम् भूत्यै भवे मम भुजङ्गशयाङ्गनाय वाग्वन्तरे मधुजितश्रितकौस्तुभेया हारामणिव हरिवीरभैर्विभाति कामप्रदा भगवतोऽपि कटाक्षमाना कल्याणमावहतु मे कमलालयायाः कालामुदारिललितो रसिकैकभारे धाराधरे स्फुरति या कलिगङ्गनेन मातुस्समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भागवनन्दनाया प्राप्तं फलं प्रथमतः खलु यत्प्रभावात् माङ्गल्यहानि मधुमासिनि मन्मथेन मय्यापतेतु सदिवं धरवीक्षणार्थम् अङ्गारसं च मकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं पुरविद्विषोऽपि ईशं निशीलतु मयि क्षणवीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टवचयोऽपि ययादयादृष्ट्या त्रिविष्टवपदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदरभित्तिरिष्टाम् पुष्टिं विशिष्ट मम पुष्करविष्टरायाः सद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन् न किञ्चन दिनं दशिशो विषण्णे सद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन् न किञ्चन दिनं दशिशो विषण्णे दुष्कर्म धर्ममपनीयधिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाः गीतेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्ते भुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै धन्यै नमोऽस्तु रमणीयगुणाधकायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नारीकनिवारणायै नमोऽस्तु दुर्भोगविजन्मभूम्यै नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु देवाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारदायुतवल्लभाय नमोऽस्तु देवी जुगुनन्दनाय नमोऽस्तु विष्णोरुरभिस्थिताय नमोऽस्तु लक्ष्मी कमलालयाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूत्यै नमोऽस्तु देवादिविरक्षिताय नमोऽस्तु नन्दात्मजवल्लभाय
नवस्तराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोनुवाक्षिणि त्वद्वन्दनानि दुरितोहरणोद्यतानि मामेव मातरं शङ्करयमृतमान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे त्वां पुरारिहृदयेश्वरी भजे सरसि जनिलये सरोजहस्ते धवलतमां सुखगन्धमाय शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् वसिष्ठस्सर्वाणि विमलचारुदत्पुतानि प्रातर्नमामि जगतां जननी अशेषयोगाधिनाथभृङ्गिनी अमृताभिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाम्बे अवधूतय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः सुवर्णीयसुधिरमूढिरल्पम् त्रयीमयी त्रिभुवनमातरं भ्रमाम् गुणाधिका गुरुधरभाग्य